विशालगुणसिन्धुरपीह लोके बिन्दूयते विघटितो न करोति किञ्चित् सत्संहतिम् घटयितुम् जननम् यदीयम् तम् केशवम् मुहुरहम् मनसा स्मरामि भव्यम् वपुस्मितमुदारमुदग्रमोजः सस्नेहगद्गदवचो मधुरम् हितम् च वात्सल्यपूर्णममलम् हृदयम् यदीयम् तम् केशवम् मुहुरहम् मनसा स्मरामि सङ्घे कलौ भवति शक्तिरिति प्रसिद्धम् जानाति हिन्दुजनता न तु तत्कथञ्चित् सम्यग् विनेतुमिह तद्धुतवान् वपुर्यः तम् केशवम् मुहुरहम् मनसा स्मरामि क्षुद्रम् न किञ्चिदिह नानुपयोगि किञ्चित् सर्वम् हि सङ्घटितमत्र भवेत् फलाय इत्थम् जनम् विनयति स्म निरन्तरम् यः तम् केशवम् मुहुरहम् मनसा स्मरामि आर्यक्षितेरिह समुद्धरणाय दास्यात् ఉగాది శుభాకాంక్షలు। ఈ సేవాజ్యోతి శరణాలయంలో ఉగాది వేడుకలు ఘనంగా నిర్వహించాము। ఉగాది శుభాకాంక్షలు। दास्यामि देहमिह सङ्घटनाम् विधातुम् निश्चित्य भीष्ममचरत् सततम् व्रतम् यः तम् केशवम् मुहुरहम् मनसा स्मरामि यो डाक्टरेति भिषजाम् पदमादधानो विज्ञातवान् भरतभूमिरुजाम् निदानम् सङ्घौषधम् समुदपादि न वञ्चयेन तम् केशवम् मुहुरहम् मनसा स्मरामि एको बहु किल भवेयमितीश्वरेच्छा सैवाभवत् सततमेव परायदन्तः एकश्च यो विहितवानिह सङ्घसर्गम् तम् केशवम् मुहुरहम् मनसा स्मरामि ऐशम् हि कार्यमिदमित्यवगत्य सम्यक् सङ्घक्रतौ घृतमिवार्पयदायुराज्यम् यो जीर्णतेऽहमजहान्नवताम् समेतुम् तम् केशवम् मुहुरहम् मनसा स्मरामि अष्टकम् केशवस्येदम् प्रातर्नित्यम् पठन्ति ये सङ्घकार्येण काठिन्यम् तेषाम् भवति कर्हिचित्